कम्पिलवासने मंसे देवतसहिताय गौरीगणसाम्बिका देवताय ॐ नस्सन्धिरात्रौ मङ्गलमण्डप्यन्तरे स्वस्ति श्रीमद्विविद्विचार श्रीत्वं नीचं सकलवृन्द्रपरिवृजमानः पदार्थसहिताय रत्नमातृ प्रिया। चाचा जी के हो जागी। वसो मम परिवेष्टते गोपाल चूड़ामणि। अरे गावा के गौतम गोत्रस्य स्वर्गीय बाबू महात्म सिंह बर्मणस्य पौत्रीं मध्याह्न शाखा देतु कत्यान सूत्रस्य त्रिपूर्वस्य गौतम गोत्रस्य श्रीमान बाबू भूयात् इति कन्या पक्षे प्रथमो शाखोचार गोत्राणां गोत्र वृद्धि भवतु। नागेश्वरी योगिनी वन्दे सुन्दरेणुका वाराही वरदाय मधु मुकुटकम्मणि संभा शृङ्गार सन्विद्या विनोदः क्रीतकीर्ति वत्सगोत्रोत्पन्नहं वत्सगोत्रोत्पन्नहं प्रप्रवाक्षि अमुकमहोदयाः पौत्रः ॐ मारुन्नाथहं पौत्रः पुत्रः ॐ रमेशी शर्माहं वत्सगोत्रोत्पन्नहं पर्वणय स्वस्ति सन्वेद भूयवे देवर्कन्यायो मङ्गलमस्त वरश्रीदेवी भवता ॐ। धर्तरे श्री रुद्र सूर्युद्र सुरबिंद पद कुर्यात् सदा मंगलम। अस्यां मध्यायन शाखा देतु कत्यायन सूत्रस्य त्रिपूर्वस्य गौतम गोत्रस्य स्वर्गीय बाबू महातन सिंह बर्मणस्य पौत्रीं मध्य समीनमकर कुर्वन्तु मंगलम। अस्यां रात्रौ मंगल मंडपाभ्यन्तरे स्वस्ति श्री नंद नंद चरण कमल भक्ति अनुराग वेद विद्या विचार चातुरी विनर्जित सकल बिंदो परि विराजमान पर पादार सहिता रचनाय मितायमान काव कौतुक चमत्कार सुरभीकृतस्य मंगल मंडपस्य तीर्थौ भौम वासरे गौतम पुत्र अमरजीत सिंह बोले अमरजीत सिंह सपत्नी को हम समस्त पितृनाम निरिस्तया नंद ब्रह्म लोक अपवाद कन्यादान कल्पोक फल प्राप्तेन वत्सगोत्राय रिजु सिंह वरेण कन्याम उत्पादे मद नारायणं परमितायाम आनंद शक्ति समन्विता स्वकीये मूल प्रकृति परम शक्त्या प्रकीटमानस्य सच्चानंद तदोरह रूपाणि सर्वाधिष्ठाने स्वज्ञान कल्पितानां महाजलोक मध्यलोक स्वर्लोक महर्लोक जनलोक तपलोक सत्यलोकानां सर्वज्ञान समन्वितः समन्विता सर्वोत्तम सर्वाधिपति श्री चतुर्मुखस्य स्वलोका प्रतिष्ठा पुरुषा। प्राणायामानं महिमंडला अंतर्गत वितल सुतल तलातल रसातल महातल पतालानाम स्वामी अधिष्ठानम अधिष्ठानम परितरे सुमेरु मंदर मंद्राचल निषिध हिमगिरी। 4 बजे तक 10 बजे तक। पत्रे दधी क्षीर गिरावत तल भीतर राजमान उत्तर गुरु हिरण्यमय रम्यक भद्राचल भाणवत। हरिवर्ष के पुत्र भ्रात्या नौ खंडवती जम्बूद्वीपे सर्वेभ्यो व्यतिरिक्ता सारथी देवांसी रिष्टा अत्यारिष्ट सुकृत क्षेत्रे भूतेनाभिलषितम् अंग बंग कालिंग कम्बोज सौरी सौराष्ट्र महाराष्ट्र उत्कल मगध मालव नेपाल केरल चोरल गौड़मल पंचाल सिंहल। हाँ चेंज कर लेते हैं, ले लो। द्रोण दसारणम विदेह विदर्भ। भैया एक बार देखिए। मैथिल कैकेय कोसल पंतु मैदू देवाल दालदर सिंधु भारत मध्य देश पर्वत काश्मीर उष्टाहार सिंधु पारसम गंधार बाह्य मूल प्रवृत्ति विशेष विशेष संपन्ने शुभ संवत्सरे उत्तरायण दक्षिणायन मासानाम मासोत्तमे मासे पुन पवित्र मासे पौष मासे होने के बोली 3 गो नाम पर पौत्र पौत्र पुत्र तथा पुत्रा 3 आदमी के नाम बोले। ततः गौतम गोत्र से स्वर्गीय श्री पूजन सिंह से पर पौत्री मध्यान्ह शाखा देतु कत्यायन सूत्र से।